ॐ श्री सिद्धिलक्ष्मी स्तोत्रम्। ॐ अस्य श्री सिद्धिलक्ष्मी स्तोत्रस्य हिरण्यगर्भ ऋषिः, अनुष्टुप् छन्दः, सिद्धिलक्ष्मीर्देवता, मम समस्त दुःख क्लेश पीडा दारिद्र्य विनाशार्थां सर्वलक्ष्मी प्रसन्नकरणार्थां श्रीमहाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थां सिद्धिलक्ष्मी स्तोत्रपाठे विनियोगः। ध्यानम्। ॐ ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद् बालकुमारिकाम्। अथ स्तोत्रम्। ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययम् विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी। तेजः प्रकाशिनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी। आकार ब्रह्मरूपेण ओङ्कारं विष्णुमव्ययाम् सिद्धिलक्ष्मी परालक्ष्मी लक्षलक्ष्मी नमोऽस्तु ते। सूर्यकोटिप्रकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपाव्यवस्थिताम् ओङ्कारपरमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धलक्ष्मीर्द्वादशे ललितात्मिका। ॐ एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकां पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः ब्राह्मणा क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीमपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्निचौराभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे सङ्ग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारणम् स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं च न वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवनि गङ्गातटे गोकुले सा श्रीतिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। ॐ श्री ब्रह्माण्डपुराणे ईश्वरविष्णु संवादे दारिद्र्यनाशनं नाम श्रीलक्ष्मीस्तोत्रं मा लक्ष्मी चरणार्पणमस्तु। हरि ओं तत्सत्। हरि ओं तत्सत्। हरि ओं तत्सत्।